वेदेश्वरी नाम्याः विधात्री नाम्याः सहदेवनवदेश्य कृष्णा नाम्याः श्रेष्ठा नाम्याः श्रेयसनवदेश्य सहाकुंस्य చెప్పండి శ్వాకులగోత్రోద్భవస్య రాశేఖనవదేశ్య శశికళానామ్యాः పగడిశ్వరగోత్రోద్భవస్య బాలాజీనవదేశ్య మానసానామ్యాः శ్రీహర్షనవదేశ్య నావిలగోత్రోద్భవస్య ఫల్గుణకుమారనవదేశ్య మధురిమానామ్యాः లోహనవదేశ్య సహాకుంభానాం సహ కుటుంబానాం క్షేమ ధైర్య విజయ వీర్య అభయ ఆయు ఆరోగ్య ఆనంద ఐశ్వర్య ప్రాప్త్యర్థం కనకనక వస్తువాహన ప్రాప్త్యర్థం ఆధారి మహాలక్ష్మి సరస్వతి జగదంబ స్వరూపిణి రాజరాజేశ్వరి సంపూర్ణ సిద్ధార్థం ప్రదోషకాల సభ పూజాంచ కరిష్యమానః స్వర్ణసుదేహమధ్యాగుణదావస్త్రాలకేత్వాయామి బ్రహ్మణాం సమాగతాజాయమానోహృదేః పూర్ణకలశోదకేన సర్వదేత్తానావాస్యాం పూజాద్రవ్యాన్ని ప్రోక్షాం గీతాద్రవ్యాన్ని ప్రోక్షాం దేవం ప్రోక్షాం ఆత్మానాం ప్రోక్షాం వేదనం దేవృత్తం విసిద్ధాం ఆభో నిర్విష్ణుతార్థం భగవతార్యానుపకార్థం पुष्पान् ददामि आवणात् पुष्पान् ददामि हरिद्रात् पूर्णं रोपयामि पुष्पपूर्णं रोपयामि अक्षतां रोपयामि माल्यार्घ्यपुष्पमालिकां रोपयामि गन्धापुष्पं मेधापुष्पवान् वृषावान् पुष्पमालिकां रोपयामि पुष्पान् रोपयामि ओम सर्वस्वरूपे सर्वेशे सर्वशक्तिये समन्विते वयेभ्यः ब्राह्मणो देवी दुर्गे देवी नमोस्तुते ओम श्रीमात्रे नमः श्रीमहाराज्ञे नमः श्रीमहासरस्वती भूतान्नो देवताय चिन्तान्नो यद्भानो सर्वान्नं यद्बाहु संसाराय सर्वाशाख्ये नमः नानादिपुष्पां रोपयामि विष्णुपत्ने स्मत्पन्ने सप्तमनामहीतले अनेकरत्नपूर्णे देवी नमोस्ते नमस्तेऽस्तु महामहिषीपीठे सर्वभूते शिल्पचक्रदास्ते महालक्ष्मी नमोस्ते सर्वाभागाभूतैलोक्यः जागेश्वरे मे महादयाचार्यमस्मस्ते आनाद्युपयामि धूपं धूपं महाधूपं धूपोऽयं राधेमुख्यतां धूपदीपान्तमध्ये दीपान्तभ्यां ज्ञाने परिमणां समर्पयामि नैवेद्यं स्वतन्त्रवासुतेनापरिञ्चयामि सायं परिञ्चते प्रथमादित्या द्रौपदीगुणात्मे महानारिकेणोपयामि भूमिपर्दां भूलोक्यामि अन्नगन्धाय नमः दक्षिणात्यामि कात्यायनात्मकुमारीमेतोनो प्रचोदयातु पुष्पाञ्जलिं समर्पयामि नीराजनं दर्शयामि
समर्पयामि योभा पुष्पं वेदा पुष्पवान् प्रजावान् दुष्मान् भवति चन्द्रमा पुष्पं पुष्पवान् प्रजावान् दुष्मान् भवति पुष्पमाल्यां समर्पयामि पुष्पै पूजयामि Namaste.
श्रीरामपवश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणप्रधान शृण्वन्नोदमिति रसादम् देवादेववादिनीवते दिनामवित्रैवतु आनो दिवो पर्वताधा सरस्वते यजतां प्रयत्नं वाग्देवे नमः श्रीगुरुभ्यो नमः हरिः ॐ धाता पुरस्ताद्यमुदानकार शक्रप्रविद्वां प्रयसदस्सः तमेव विद्यानोदयोदे नान्यपन्थायनाय विद्धते राजाधिराधाय प्रसख्यसाहिने नमो वयं वै श्रवणाय भूमहे समे कामाय मग्नो कामेश्वरो वै श्रवणो धातु कुबेराय वै श्रवणाय महाराधाय नमः यो वेदान्तस्वरप्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रवक्तरीणस्य महेश्वरः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्रीमहाकाली महालक्ष्मी महासरस्वती सुप्री श्रीराजराजेश्वरी देवी नमः पूजा समये ओम स्वस्ति मंत्रार्थात्यात्मार्गमहातोर्णन्तो आस्तु पूजा समये ऋग्वेद सेवामवधारयाम ओम आतो नैन्द्रं क्षमन्तं चित्रं ग्रामं सद्गृहाय महास्ते दक्षिणेन हरि ओम स्वस्ति ओम यजुर्वेदमवधारयाम यजेत्वो जेत्वो वायवस्तो देवो वैदं प्राक्वैतश्रेष्ठतमाय कर्मणि हरि ओम स्वस्ति ओम नतः सामगानप्रिय सामवेदमवधारयाम ओम ऊहा अहमस्मि प्रथमदारदास्य पूर्वं देवेभ्यो अमृतस्य नाम यो माददातु सैतेव अहमन्नमदन्तमात्मे अहं विश्वं भुवनमव्यभवान् सुवर्णज्योतिः एवं वेद हरि ओम स्वस्ति अथर्वण वेद प्रिय अथर्वणोधारयाम शन्नो देवी अभिष्टयामो भवन्तु वितये श्रियो अभिष्टवन्तु नः हरि ओम स्वस्ति अतः श्रीराजराजेश्वरी देवी नमः दीक्षातः उपनिषद्वाक्यमवधारयाम दीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तश्रीक्षाध्यायः सह नौ यशः श्रीराजराजेश्वरी नमः पंचांग सेवामवधारयाम तिथेषु आत्मोदे भाराधैश्वर्धन नक्षत्रादे पापं योगाद्योगवानं कर्णाकादिच पंचांग पवनोत्तमं हरि ओम स्वस्ति श्रीराजराजेश्वरी नमः भागवत सेवामवधारयाम श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसुतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्याननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपम
लभ्यते नातो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिप्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनघ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्न्यौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं स्वामिमौ पुरुषौ लोके क्षरच्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षरमुच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विभक्तव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ईश्वरी श्रीचक्रराज सिंहासनेश्वरी श्रीललिता अम्बिके भुवनेश्वरी आगमवेद कणामय रूपिणी आगमवेद कणामय रूपिणी अखिल चराचर जननी नारायणी नागकङ्कण नटराज मनोहरी ज्ञानविद्येश्वरी
కంచితమేశ్వరి జగమునంతట నిన్ను చూసేడి భాగ్యము జనని నాకీయవే కంచితమేశ్వరి శ్రీచక్రరాజ సింహాసనేశ్వరి శ్రీలలిత అంబికే భువనేశ్వరి ఉన్నత జనులతోడ ఉత్తమ జన్మనిచ్చి ఉన్నత జనులతోడ ఉత్తమ జన్మనిచ్చి ఉన్నతి పాపములను తొలగించినావే నిర్మలమైన మదిని నిరతము నీయవే నిర్మలమైన మదిని నిరతము నీయవే నిత్య కళ్యాణి భవాని పద్మేశ్వరి నిత్య కళ్యాణి భవాని పద్మేశ్వరి శ్రీచక్రరాజ సింహాసనేశ్వరి శ్రీలలిత అంబికే భువనేశ్వరి చింతలు వేగతీర్చి చింతలు వేగతీర్చి వేధించే వ్యధలు తీర్చి ఛేదించు మాయలన్నీ చూపించు మాతము తల్లి ఆదరించి కావవేమి మహిమలెల్ల కావనివే ఆదరించి కావవేమి మహిమలెల్ల కావనివే అభయము నీవే అమ్మా అభయము నీవే అమ్మా అఖిలాండేశ్వరి అభయము నీవే అమ్మా అఖిలాండేశ్వరి శ్రీచక్రరాజ సింహాసనేశ్వరి శ్రీలలిత అంబికే భువనేశ్వరి अस्मिन् ग्रामे राष्ट्रे देशे समस्त भक्तमहाजनानां नाना गोत्रोद्भवानां नाना नामधेयानां सह प्रवर्गाणां च क्षेमस्य धैर्यवीर्याभयारोग्यैश्वर्यापृथिवीवधूं भूयात्मान्तु तदास्तु आलयमुनिवदुर्गाणां नाना गोत्रोद्भवानां नाना नामधेयानां सह प्रवर्गाणां क्षेमस्य धैर्यवीर्याभय आयुरारोग्यैश्वर्यापृथिवीवधूं तदास्तु धर्मसुजयो सधर्मसनाजो कल्याणमस्तु वेदोक्तं पुष्पाञ्जलिं समर्पयामि ताः महामङ्गल निराजनैवाक्यैश्यमाना
नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी। अनन्तकोट्यां दक्षिणस्कारां समर्पयामि। पूज्यान्ते पुनः पूजान्ते करिष्ये। छत्रं समर्पयामि, ताम्रां मेजयामि, रत्नं दर्शयामि, गिरिपुरुषावयामि, आन्धोलिकान् आरोहयामि, अश्वान् आरोहयामि, गजान् आरोहयामि, वेदपारायणं समर्पयामि, शास्त्रपारायणं समर्पयामि, पुराणाशरणं समर्पयामि, पञ्चाङ्गं शरणं समर्पयामि, समस्तायोक्तार, दैवोक्तार, भक्तोक्तार, यज्ञोक्तार, नामोक्तार, पूजां समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा प्रसादना वाक्ये स्वभावा करोमि सकलं तस्मै नारायणाय समर्पयामि। अभिकाराय शुद्धाय परमात्मे देवरूपाय विष्णुवे प्रभविष्णवे विष्णु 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 मोदास्तां दृष्टापयामि। या